व्याख्या मुद्रां करसरसिजे पुस्तकं शंखचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतवृषदैरंशभिप्लावयन्माम् आविर्भूयाद्दनगमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्य व्याख्याने। अचश्च इति सूत्रस्य व्याख्यानं पूर्वदिने भवति स्म, किञ्चिदवशिष्टमासीत्, तस्मिन् विषये किञ्चित् विचार्यते। भवन्तः एतत् पठितवन्तः यत् अचश्च इति सूत्रम् उकालो झ्रस्व दीर्घ प्लुतः इति सूत्रात् अनन्तरं वर्तते। अतः तत्र अचः इत्यस्य षष्ठ्यन्तपदस्य तत्र सम्बन्धः भवति न वा भवति, किम् अचस्य इति सूत्रस्य तत्र स्थिति स्वीकरणीया, अनुवृत्तिर्वा स्वीकरणीया न वा स्वीकरणीया इत्यस्मिन् विषये कश्चन विचारः भगवता भाष्यकारेण विहितः वर्तते। तथा एव तत्र भाष्यकारः कथयति अथ पूर्वस्मिन् योगे अजग्रहणे सति किं प्रयोजनम्। यद्यपि अचस्य इति सूत्रस्य तत्र आवश्यकता अपि नास्ति, यतो हि अजग्रहणं तत्रापि वर्तते एव। उकालो झ्रस्व इति अच् इति वर्तते, तत्रैव अजग्रहणस्य प्रयोजने वक्तुं शक्यते। अचस्य इति सूत्रम् एतद् वर्तते एव, एतस्मादेव अचः इति पदस्य तत् ग्रहणं स्यात् वा तत्सूत्रे अर्थात् उकारो झ्रस्व दीर्घप्लुते इति सूत्रे अजग्रहणस्य किं प्रयोजनं वर्तते इति प्रश्नः भगवता भाष्यकारस्य। प्रदीपकारः अपि तथैव कथयति यहैव तदजग्रहणं क्रियतां पूर्वसूत्रे तु न वक्तव्यमिति। एवं रूपेण कश्चन प्रश्नः भवति। भाष्यकारः वार्तिककारश्च उभौ अपि इमं प्रश्नम् उत्तरतः अजग्रहणं संयोगात् समुदाय निवृत्त्यर्थम् अजग्रहणमत्र वर्तते। किं संयोग निवृत्त्यर्थम् असमुदाय निवृत्त्यर्थञ्च। असमुदायः अच न भवति। एवं रूपेण तत्र संयोग निवृत्त्यर्थं यथा वर्तते, यथा प्रतक्ष्य प्ररक्ष्य प्रतक्ष्य प्ररक्ष्य इत्यत्र चेत् अत्र क ष इति संयोग ष इति भवति। तत्र क इत्यस्य अर्धमात्रा ष इत्यस्य अर्धमात्रा उभयोः हलोः समुदायं गृहीत्वा तत्र एकमात्र भवति। तस्यापि ह्रस्व इति संज्ञा स्यात्। दोषस्य का स्यात्
ह्रस्वस्य प्रीति पीति कृति तुक् इत्यनेन तुगागमः स्यात्। तेन प्ररक्ष्त्य प्रतक्ष्त्य इति रूपं स्यात्, न तु प्ररक्ष्य प्रतक्ष्य इति। अतः तत्र अजग्रहणं करणीयं पूर्वसूत्रं। तेन एकमात्रिकस्य अचः एव ह्रस्व इति संज्ञा भवति, अन्यस्य न भवति। अतः संयोग निवृत्त्यर्थं प्रत्यक्ष संयोगस्य हल संयोगस्य तत्र न भवेत् तत्र ह्रस्वादि संज्ञाः। एतदर्थम् अत्र अजग्रहणं करणीयम्। अच समुदाय निवृत्त्यर्थम् अपि यथा तितौ छत्रम्, अत्र ता घटकः आकारः उ इति ति त उ, अत्र अ उ इति समुदाय। तत्र अ उ इति समुदायस्य अ इत्यस्य एका मात्रा उ इत्यस्य एका मात्रा आहत्य तत्र मात्रा द्वयम्, तेन तस्य दीर्घसंज्ञा स्यात्। तेन किं भवेद् वा? दीर्घाति सूत्रेण अत्र तुगागमस्य, पदान्ताद् इति सूत्रेण वा तुगागमः स्यात् विकल्पेन। तेन तत्र तुगागमे सति अत्र स्वरूपस्य भिन्नता स्यात्। एवं विचार्य एव उकालो झ्रस्व दीर्घप्लुतः इति सूत्रे अच् ग्रहणं कृतं वर्तते। तेन यः अच् एकमात्रिकः तस्य ह्रस्व इति संज्ञा, यः द्विमात्रिकः तस्य दीर्घ इति संज्ञा, यश्च त्रिमात्रिकः तस्य प्लुत इति संज्ञा भवति। अचः एव एताः संज्ञा भवन्ति, हल समुदायस्य असमुदायस्य वा न भवन्ति इति अजग्रहणेन एतत् निर्णीतं भवति। एतदर्थं तत्र पूर्वसूत्रे अजग्रहणम् आवश्यकं वर्तते इति विचारः अत्र अचस्य इति सूत्रस्य अन्तिमः विचारः सञ्जातः। अधुना तत्र सूत्रद्वयं सहैव भगवता भाष्यकारेण व्याख्यातम्। तच्च सूत्रद्वयं किमस्ति? उच्चैरुदात्तः नीचैरनुदात्तः। उच्चैरुदात्तः नीचैरनुदात्तः इति अनयोः सूत्रयोः सिद्धान्तकौमुद्यां तत्र प्रतिपादितमस्ति। अनयोः अर्थः वृत्तिरूपेण यत् तत्र सभागेषु तत्र ताल्वादिषु सभागेषु स्थानेषु ऊर्ध्वभागः निष्पन्नः अच उदात्तः। तो ताल्वादिषु सभागेषु स्थानेषु ऊर्ध्वभागे निष्पन्नः अज उदात्तः। सभागेषु ताल्वादिषु सभागेषु स्थानेषु अधोभागे निष्पन्नः अच अनुदात्तः। एवं रूपेण कश्चन अर्थः उच्चैरुदात्तः इति सूत्रस्य नीचैरुदात्तः इति सूत्रस्य तत्र विहितः वर्तते। एवमेव तत्र काशिकायामपि तथैव विहितमस्ति। तत्र उच्चैरुदात्त इति सूत्रस्य अर्थः तत्र विहितः यत् ताल्वादिषु हि भागवत्सु स्थानेषु वर्णा निष्पद्यन्ते तत्र यः समाने स्थाने ऊर्ध्व भागे भाग निष्पन्नः अच स उदात्त संज्ञो भवति।
यस्मिन् उच्चार्यमाणे गात्राणाम् आयामः निग्रहः भवति रुक्षता असन्निग्धता स्वरस्य संवृतता कंठस्य तेषाम् उदात्त इति संज्ञा भवति। एवमेव नीचैरनुदात्त इति सूत्रस्यापि अर्थः काशिकायां कृतः वर्तते। नीचैः उपलभ्यमाना यः अच सः अनुदात्त संज्ञा भवति यस्मिन् उच्चार्यमाणे गात्राणाम् अन्नोपसर्गः अन्नोपसर्गाणां मार्दवम् भवति स्वरस्य मृदुता स्निग्धता कंठ विवरस्य ऊरुता अर्थात महत्ता त्वं संसिम इत्येव रूपेण। अतः ते वर्णाः अनुदात्त संज्ञाः भवन्ति एव रूपेण तत्र व्यवहारः कृतः वर्तते। अयं सर्वोऽपि व्यवहारः अतीव तत्र विचारं विधायैव कृतो वर्तते। कश्चन अत्र अस्माभिः अपि विचारः करणीयः यत् सर्वेषां वर्णानाम् उच्चारणं भवति सामान्येन प्रायः सर्वे कुर्वन्ति, किन्तु अयम् अच् उदात्तः अनुदात्तः स्वरितो वा वर्तते एतस्य ज्ञानं कथम् अस्मासु भवेत् नाम कथं वयम् अयं वर्णः उदात्तः एतस्य ज्ञानम् अस्मासु भवेत्। यद्यपि वैदिकाः ते एतस्मिन् विषये शिक्षिताः भवन्ति इति कृत्वा तेऽपि वेदमन्त्राणामेव तत्तत्स्थल विशेषे उदात्तं अनुदात्तं स्वरितं वा पठन्ति, किन्तु लोके तेऽपि तत्सदृशमेव आचरन्ति। एतस्य ज्ञानं कथं स्यात् इति विचारणीयमस्ति। पूर्वं वयं भाष्यकारमेव पश्यामः। भाष्यकारः किं कथयति? भाष्यकारः एकस्मिन् विषये यत् कथयति तत् वयं पूर्वं तत्र विचार्यते। उच्चैरुदात्तः नीचैरुदात्तः इति सूत्रे भाष्यकारः कथयति किं षष्ठी निर्दिष्टम् अधिग्रहणम् अनुवर्तते उताहो न। अर्थात अचश्च इति सूत्रात् अचः इति षष्ठ्यन्तं पदम् उच्चैरुदात्तः नीचैरनुदात्तः इति सूत्र विषये तस्य अनुवर्तनं भवितुमर्हति न वा इति तावत् प्रश्नः। भाष्यकारः एतस्मिन् विषये अचस्य इति सूत्रस्य षष्ठ्यन्तस्य पदस्य अत्र अनुवृत्तिर्भवतु न वा भवतु तत्र कः विशेषः किं चातः? तत्र पूर्वम् अचस्य इति सूत्रात् अचः इति षष्ठ्यन्तं पदम् अत्र अनुवर्तते इति नियमं मत्वा अत्र पूर्वं विचारः भवति। यद्यनुवर्तते ह्रस्वस्वरप्राप्तौ व्यञ्जनम् अविद्यमानवत् भवति तेषा परिभाषा न प्रकल्पते। कथं हलो नाम स्वरप्राप्तिः स्यात् एवं तर्हि निवृत्तं बहूनि एतस्याः परिभाषायाः प्रयोजनानि। एका तत्र उक्तिः वर्तते वैयाकरण नये यत् एते उदात्त अनुदात्त स्वरित स्वराः केवलम् अचः भवन्ति, हलः भवन्ति न वा भवन्ति इत्यस्मिन् विषये यद्यपि कुत्रापि साक्षात् उल्लेखः नास्ति, किन्तु भाष्यकारः एतस्मिन् विषये विचारयति। यदा अहं शास्त्री प्रथम वर्षे आसम् तस्मिन् समये यदा तत्र तत् इति शब्दः तस्य दादिना सूत्रेण अक्तं भवति तर्हि तस्य आकारस्य कः स्वरः स्यात्?
इत्यस्मिन् विषये अस्माभिः अस्माकं गुरुवः पृष्टाः। ते कथितवन्तः तत्र अनुदात्तस्थानिकः यः स्वरः सः अनुदात्तः भवति। अनन्तरं तेपि अस्माभिः पृष्टाः कथं तत्र अनुदात्तः भवति, किन्तु यतोहि भाष्यग्रन्थः पाठ्यक्रमे नवाह्निकमात्रमेव प्रायः प्रचलति, उच्चार्युदात्त इति सूत्रविषये किम् उल्लिखितं वर्तते प्रायः समेषां ज्ञानं न भवति इति कृत्वा तेपि तस्मिन् विषये किञ्चित् कथितवन्तः। किन्तु अयं प्रश्नः मम समक्षं पूर्वमपि जागृतः एव आसीत्। यदा उच्चार्युदात्त इति सूत्रस्य भाष्यम् अस्माभिः अधीतं तदा ज्ञातं भाष्यकारः स्वयमेव तत्र कथयति यत् अत्र हलस्वर प्राप्तो व्यञ्जनम् अविद्यमानवत् भवति। एतस्मिन् विषये कैयटः किञ्चित् प्रतिपादयति। सत्याम् अचः इत्यस्य अनुवृत्तौ समासस्य इति अन्तोदात्तत्वं राजपुरुषः इत्यादौ एव स्यात्, न तु राजदृशत् इत्यादौ षकारस्य। अर्थात यदा अचः इत्यस्य अनुवृत्तिर्भवति तो समासस्य यः अन्तः, समासस्य इति सूत्रं वर्तते, तो समासस्य यः अन्त्यः तस्य स्वरः भवति अर्थात उदात्तः भवति। राजपुरुष इत्यत्र षकारस्य स्यात्, परन्तु राजदृशद् इत्यत्र अन्त्यः दकारः वर्तते, तस्य स्थाने न भवति यदा अचः इत्यस्य अनुवृत्तिर्क्रियते। एतत् प्रयोजनं भवति। असत्यां तु अनुवृत्तौ समासस्य यो अन्तः, तो अत्र राजदृश इत्यत्र दकारः, तो दकारस्य स्थाने तत्र उदात्तता स्यात्, तो तर्हि तत्र स्वरप्राप्तौ व्यञ्जनस्य अविद्यमानवद् भवति। अर्थात् तत्र व्यञ्जनं तत्र समासस्य इति यत् सूत्रं वर्तते तत् सूत्रस्य कृते स्वरविधानसमये दकारः अविद्यमानवत् भवति, अर्थात् दकारं न पश्यति समासस्य इति सूत्रं। तेन अन्त्यः भवति दृशदित्र षकारः, स एव अन्त्यः इति मत्वा तत्र उदात्तस्वरं विदधाति इति भाष्यकारस्य तात्पर्यम्। अत्र एतस्मिन् विषये इयं परिभाषा यतो नावः इत्यत्रापि अनाविति प्रतिषेधविषये ज्ञापिता वर्तते, अन्यथा नाव्यम् इत्यत्रापि नकारस्य अयोग्यत्वात् आकारस्य च अनादित्वात् अत्र उदात्तत्वं न स्यात्। अतः अनावः इति अनाविति प्रतिषेधस्य का आवश्यकता इति तत्र उक्तं वर्तते। तेन व्यञ्जनस्य विद्यमानः भवति इति कृत्वा अत्रापि भवितुमर्हति इति एतदर्थम् अत्र अनावः इति चरितार्थं भवति। एवं तत्र कश्चन भूयान् विचारः तत्र दत्तः वर्तते। अत्रैव अग्रे तत्र विचारः भवति, तत्रैव विचारसमये एतस्मिन् विषये नागेशभट्टः प्रदीपकारः कथयति स्वत एव हलः अनुदात्तत्वं भवतु। अर्थात यद्यपि विधानभाव वर्तते तथापि हल अनुदात्तः भवति इति भवतु इति कथयति। अनन्तरं कथयति अजुपरागवशात् वा अचः समीपस्थाने सत्वात् यथा तस्य अचः उच्चारणं भवति तस्य उपरञ्जनं हलि अपि जायते, अतः हलि अपि तथैव स्वरस्य उच्चारणत्वं जायते इति तात्पर्यम्। तो एवं विचारः अत्र जातः यदा अचः इत्यस्य अनुवृत्तिर्क्रियते तदा अत्र
हलः तत्र स्वर प्राप्तिः न भवति। एवं एतादृशः विचारः तत्र सञ्जातः। तत्र प्रश्नः भवति, एषा परिभाषा अपि कर्तव्या, बहूनि एतस्याः परिभाषा प्रयोजनानि एवं रूपेण संसाधितम्। अत्र पुनः एकः प्रश्नः उदेति, यतोहि उच्चैरुदात्तः इत्यत्र अच उदात्तः भवति। तो अच इति प्रथमान्तस्य पदस्य तत्र आवश्यकता वर्तते। अचस्य इति सूत्रे अचः इति षष्ठ्यन्तं पदं वर्तते। तर्हि पुनः प्रश्नः भवति, यत् अचः इति षष्ठ्यन्तं पदमत्र अनुवर्तते, आवेशित अच इति प्रथमान्तम् अनुवर्तते। तो अच इति प्रथमान्तस्य अनुवृत्तिर्कथं स्यात्? यतोहि अत्र स्वरूपद्वयं कर्तुं शक्यते। प्रथमं स्वरूपम् अचः इति यत् षष्ठ्यन्तं पदं वर्तते, तत्र विभक्ति परिणामं विधाय अत्र प्रथमान्तत्वेन तस्य अनुवृत्तिः करणीया। एकः नियमः। अपरश्च उकारो झ्रस्व दीर्घप्लुतः इति सूत्रे अच इति प्रथमान्तं पदं वर्तते, तस्य प्रथमान्तस्य अच इति पदस्य उकारो झ्रस् इति सूत्रात् अनुवृत्तिः करणीया इत्यपि वक्तुं शक्यते। किं करणीयमत्र? कीदृशः विचारः अत्र करणीयः इति तावत् विचार्यते। भाष्यकारः कथयति, अत्र प्रथमानिर्दिष्टम् अजग्रहणम् अनुवर्तते उताहो न एव रूपेण। अर्थात अच इति प्रथमान्तस्य पदस्य अनुवृत्तिः करणीया, अर्थात उकारो झ्रस्य दीर्घप्लुतः इति सूत्रात् अच इति पदस्य अनुवृत्तिः करणीया, अथवा अचस्य इति सूत्रात् षष्ठ्यन्तस्य अचः इत्यस्य अनुवृत्तिः करणीया। किमत्र प्रयोजनम्? एतस्मिन् विषये कैयटः कथयति, ननु को विशेषः यावता यत्र स्वरो विधीयते तत्र व्यञ्जनस्य विद्यमानत्वात् अचे भविष्यति। अर्थात अच इत्यस्य आवश्यकता नास्ति। स्वरकर्तव्यतायां व्यञ्जनस्य यदा विद्यमान भवति तर्हि अचः एव तत्र उदात्तानुदात्तः स्वरितः स्यात्। किमर्थम् एतस्य अनुवर्तनेन? तदा उच्यते, अनुदात्ते र इत्यादौ अनुवादेऽपि न दोषः, स्वत एव हलः अनुदात्तत्वं भवतु अजुपुरागवशात् वा, तो तत् अनुवादेन कार्यविधाने न कश्चित् विशेषः। अर्थात अनुवादेनापि कार्यविधाने तत्र दोषः न भवति। एवं तर्हि न्याय व्युत्पादनार्थः एव अयं विचारः। अर्थात न्यायस्य व्युत्पादनाय अयं तत्र अधिग्रहणं कर्तव्यं वा न वा कर्तव्यम् इति विषये तत्र विचारः करणीयः। नागेशभट्टापि एतस्मिन् विषये विचारयति, कथयति, न च अचः स्थाने हलापि उदात्तादि शब्देन प्रत्यायितः स्यात्। अर्थात यथा अचः स्थाने हलापि उदात्तादि शब्देन तत्र ज्ञानं भवेत् इति न वक्तुं शक्यते। कथं? तत्र अन्तरतम परिभाषाया अप्राप्ते। अन्तरतम परिभाषा अत्र न प्रवर्तते। ननु स्वरशेषायाः अविद्यमानात् परिभाषा अन्यत्र अप्राप्ते तत्र दोषः। तत्र उच्यते अनुदात्तादेन इति तत्र इत्यादौ अनुवादेऽपि तत्र दोषः न भवति। त्रैश्वर्यवशात् तेषाम् अनुदात्तत्वमपि विशेषस्वरा प्राप्ता, स्वस्वर एव तिष्ठते। अर्थात अचः स्थाने एव स्वरः भवति, अन्यस्य स्थाने न भवति। एवं रूपेण कश्चन विचारः भवति। पुनः प्रश्नः भवति, किम अच इति पदस्य अनुवृत्तिर्विधेया वा न वा विधेया? किंच अर्थानुवृत्त्या, अर्थात अर्थानुवृत्ति इत्यस्य किंच अर्थानुवृत्त्या
उच्यते बाढम् अर्थः यद्येते व्यञ्जनस्यापि गुणाः लक्ष्यन्ते। तत्र अनुवृत्तिर्भवितुमर्हेत् कदा यदा एते यदि एते व्यञ्जनस्यापि गुणाः लक्ष्यन्ते, अर्थात् एते उदात्तादयः स्वराः यदा व्यञ्जनस्यापि गुणाः भवेयुः तदा अर्थस्य तत्र अनुवृत्तिः कर्तुं शक्यते। उच्यते तावत् ननु च प्रत्यक्षम् उपलभ्यते इखेतुर्जेत्वा। अत्र यथा इखे इत्यत्र यः स्वरः वर्तते तस्यैव स्वरस्य स्थितिः षकारेऽपि दृश्यते। एवमेव तुवो इत्यत्र जे इत्यत्र ऊर्जे इत्यत्र जे इत्यत्र यः स्वरः सैव स्वरः तत्र जे जकारेऽपि दृश्यते। तदा एवं वक्तुं शक्यते यत् अत्र व्यञ्जनेऽपि स्वरस्य स्थितिः वर्तते। यतो इखेत्वोर्जेत्वा इत्यत्र इकारः तत्र अनुदात्तः, श्रे घटकः एकारः उदात्तः, तवो घटकः यः ओकारः सः अनुदात्तः, जे घटकः यः एकारः सोऽपि उदात्तः। एतेषां तत्र तादृशस्य गुणस्य उदात्तादीनां गुणानां तत्र स्थितिः दृश्यते। तथा कथं वक्तुं शक्यते यत्र तथा प्रतीतिर्न भवति। ननु प्रत्यक्षम् उपलभ्यन्ते इखेत्वोर्जेत्वा। अत्र एतस्मिन् विषये भाष्यकारः समादधाति नैते व्यञ्जनस्य गुणाः, अर्थात् उदात्तः अनुदात्तः स्वरितः एते गुणाः व्यञ्जनस्य न सन्ति। नैते व्यञ्जनस्य गुणाः किं तु अच एव एते गुणाः सन्ति। तर्हि प्रश्नः भवति, तर्हि व्यञ्जनेषु तेषां स्वराणां श्रुतिः कथं भवति? भाष्यकारः समादधाति तत्सामीप्यात् व्यञ्जनमपि तद्गुणमुपलभ्यते। अर्थात उदात्ताच् समीपवर्ती यः व्यञ्जन वर्णः तत्रापि उदात्तवत् प्रतीतिर्जायते। अनुदात्त समीपवर्ती यः व्यञ्जन वर्णः तत्र अनुदात्तस्य प्रतीतिर्जायते, स्वरस्य प्रतीतिर्जायते। तत्सामीप्यात् व्यञ्जनमपि तद्गुणम् उपलभ्यते। भाष्यकारः तस्मिन् विषये लौकिकम् उदाहरणं प्रस्तौति। कथम् उपलभ्यते उच्यते तावत् तद् यथा द्वयोः रक्तयोः वस्त्रयोर्मध्ये शुक्लं वस्त्रं तद्गुणमुपलभ्यते। यदा वस्त्रद्वयं रक्तं स्यात्, तयोः वस्त्रयोः द्वयोः मध्ये एकं शुक्लं वस्त्रं वर्तते। उभयोः रक्तवर्णयोः वस्त्रयोः मध्ये विद्यमानस्य शुक्लवर्णस्य वस्त्रस्य तत्र उपरागवशात् यत् रक्तिता रक्तिमायाः प्रतीतिर्जाय रक्तिम्नः प्रतीतिर्या जायते सा प्रतीतिः तत्र कथं भवति? उपरागवशात् भवति। एवं बदर पिटके रिक्तको लोहकंसस्तद्गुण उपलभ्यते। बदर पिटक नाम यस्मिन् पात्रे बदरी फलम स्थाप्यते तद् बदर पिटकं कथ्यते। तत्र रिक्तकः लोहकंसः, रिक्तकः लोहकंसः नाम आदर्शः दर्पणमिति। रिक्तकः इत्यस्य किं तात्पर्यं?
घर्षणेन उज्ज्वलीकृतः, रिक्तका नाम घर्षणेन उज्ज्वलीकृतः यः लोहकंसा नाम आदर्शः स एव आदर्शः रिक्तकः लोहकंसः कथ्यते। तो तत्र किं भवति? तत्र बदरिपीठिके रिक्तकः लोहकंसः यत् तत्र तद्गुणः उपलभ्यते तादृशैव तत्र तेषां बदरिफलानां स्थितिर्दृश्यते, तादृशं स्वरूपं तत्र ज्ञायते। किन्तु तस्य दर्पणस्य यत् स्वरूपं तत्तु स्वच्छमेव वर्तते, तत्र तस्य किमपि भिन्नं स्वरूपं नास्ति, किन्तु उपरागवशात् तत्र तादृशस्य प्रतीतिर्जायते। एवमेव व्यञ्जनवर्णेष्वपि उदात्तादीनाम् अजवर्णानां सामीप्यात् तत्र क्वचित् उदात्तस्य प्रतीतिर्दृश्यते, क्वचित् अनुदात्तस्य प्रतीतिर्दृश्यते, क्वचित् स्वरितस्य प्रतीतिर्दृश्यते। किन्तु वास्तवेन तत्र व्यञ्जनवर्णेषु उदात्तादीनां स्वराणां विस्तृतिः नास्ति, तो हि अचामेव उदात्तादि संज्ञाः भवन्ति इति तात्पर्यम्। पुनः प्रश्नः भवति कुतो नु खल्वेतत् अच एते गुणाः स्युः तत्सामीप्यात् व्यञ्जनमपि तद्गुणम् उपलभ्यते न पुनर्व्यञ्जनस्येते गुणाः स्युः तत्सामीप्यात् त्वजपि तद्गुणः उपलभ्येत इति अत्र दृढेन प्रतिपादयति। कथम एते अचः एव गुणाः उच्यते तावत्। अच एते गुणाः स्युः तत्सामीप्यात् व्यञ्जनं तद्गुण उपलभ्यते, एतदपि शोभनमस्ति। किन्तु एते व्यञ्जनस्य गुणाः न सन्ति। किं प्रमाणमत्र? न पुनः व्यञ्जनस्य एते गुणाः, यतो हि तत्सामीप्यात् अजपि तद्गुण उपलभ्येत, अर्थात व्यञ्जन समीपवर्तिनः ये अचः सन्ति तेष्वपि व्यञ्जनस्थ ये उदात्तादिगुणाः तेषु तेषाम् उपलब्धिर्भवेत्। यथा स्वरसामीप्यात् व्यञ्जनमपि तद्गुण उपलभ्यते तथा व्यञ्जनमपि तत्सामी स्वरसामीप्यात् अत्सामीप्यात् तत्र उदात्तादिगुणः तत्रापि उपलभ्येत। एवं अपि च अंतरेण व्यञ्जनम् अच एवैते गुणाः उपलभ्यन्ते। अंतरेण इत्यस्य किं तात्पर्यम्? अंतरेण व्यञ्जनम् अर्थात व्यञ्जनं विनैव केवलं यत्र स्वराणामेव अर्थात अचामेव उच्चारणं भवति तत्रापि उदात्तादीनां गुणानां तत्र प्राप्तिर्भवति। किन्तु व्यञ्जनानाम् उच्चारणम् अचं विना न भवितुमर्हति। भाष्यकारः प्रतिपादयति न पुनः अंतरेणाचं व्यञ्जनस्योच्चारणमपि भवति। उच्चारणमपि न भवितुमर्हति व्यञ्जनं विना। अतएव व्यञ्जनस्य व्युत्पत्तिका वर्तते अचं विना विगता अंजना अभिव्यक्ति यश तद्व्यञ्जनम्। अचं विना यस्य उच्चारणं न कथमपि भवितुमर्हति। कदाचित् क्रियते चेत् तत्र अशुद्धमेव उच्चारणं तस्य अशुद्ध उच्चारणं कथमपि भवितुमर्हति इति कृत्वा व्यञ्जनस्य उच्चारणं कर्तुं शक्यते अचं विना। अपि च व्यञ्जनं चार्धमात्रिकम् इति तत्र प्रमाणं वर्तते। अस्माकं यत् सामर्थ्यम् उच्चारणस्य वर्तते तच्च स्वातन्त्र्येण तत्र एकमात्रिकस्य उच्चारणे वयं कर्तुं शक्नुमः। फलतः व्यञ्जनम् अर्धमात्रिकं वर्तते तस्य उच्चारणम् अस्माभिः सम्भवं नास्ति। इति कृत्वा अचः साहाय्यम् अस्माभिः गृह्यते। अतएव अचं विना विगता अंजना अभिव्यक्ति उच्चारणं यस्य तत् व्यञ्जनम् इति व्यञ्जन शब्दस्य व्याख्यानं ज्ञायते। एवमेव स्वरस्यापि तादृशी व्युत्पत्ति स्वयं भाष्यकारः विदधाति। अन्वर्थं खल्वपि निर्वचनं स्वयं राजन्त इति स्वराः।
इति निर्वचनं वर्तते। स्वयं राजन्ते, राजन्ते नाम अन्यवर्णसाहाय्यं विना ये उच्चारण विषयाः भवन्ति ते स्वराः। कस्यापि वर्णविशेषस्य उच्चारणे साहाय्यं ते न गृह्णन्ति इति कृत्वा ते स्वराः वर्तन्ते। किन्तु व्यञ्जनं किं भवति? अन्वक् भवति व्यञ्जनमिति। व्यञ्जनं तु स्वरम् आश्रित्य उच्चारण विषयः भवति, अतएव अन्वक् भवति। अनुगच्छन्ति इति अन्वक्, अनुगच्छन्ति इत्यर्थः। अर्थात तत्र व्यञ्जनम् अचम् आश्रित्य ते उच्चारण विषयः भवति। अन्वक् भवति व्यञ्जनम्, अर्थात अचः साहाय्यम् आश्रित्य उच्चारण विषयो भवति। अतएव कैयटः प्रतिपादयति यत् तत्र विविधं गच्छति उपरागवशात् इति व्यञ्जनम् इति निर्वचनं कृतवान्। उपरागश्च पूर्वापरा सन्निधानेपि परेण अचा ह्रस्वो भवति न पूर्वे। अत्र उपराग अर्थात संबंधः पूर्वेपि भवितुमर्हति पश्चादपि भवितुमर्हति, किन्तु उपरागश्च पूर्वपरात् सन्निधानेपि परेण अचा हलः भवति। अर्थात यदा व्यञ्जनात् परः अच भवति तमेव तत्र स्वरम् आश्रयति इत्यर्थः। फलतः अत्र इत्थं जातं यत् प्रथमान्तस्य अचः अनुवृत्तिर्विधेया, षष्ठ्यन्तस्य अचः अनुवृत्तिर्न विधेया इति प्रमाणितं जायते। अधुना मुख्यः विचारः आयाति यत् उच्चैः उदात्तः, उच्चैनां यः उच्चैः स्वरेण उच्चारयति सः तत्र उदात्तः भवति। यश्च नीचैः स्वरेण उच्चार्यते स अनुदात्तः भवति इति कश्चन अर्थः एतस्य प्रतीयते। किन्तु भाष्यकारः कथयति सर्वेषाम् उच्चारण सामर्थ्यं स्वरूपं च भिन्नं भिन्नं जायते। कश्चन एवं भूतः जनः यः अतीव उच्चस्वरेण वर्णानाम् उच्चारण विधाने समर्थः भवति, सः यदा नीचैः तत्र स्वरम् उच्चारयति तादृशम् उच्चारणं कस्यचित् अन्यस्य जनस्य उच्चैः उच्चारणेन भवति। अनेन किं स्यात्? यः उच्चैः स्वरेण उच्चारयति तस्य यत् सामर्थ्यं तत्सामर्थ्यं तत्र लघु वर्तते, तस्य कृते यः उदात्तः वर्तते, यस्य उच्चारणम् अतीव उच्चैः वर्तते, तस्य कृते तत् अनुदात्तः स्यात् सः वर्णः। अतः उच्च नीचस्य अनवस्थित्वात् संज्ञा प्रसिद्धिः इति वार्तिकस्य स्वरूपं वर्तते। इदम् उच्चम् इदं नीचम् इति अनवस्थित पदार्थकम्, अर्थात पदार्थं तत्र व्यवस्थितं नास्ति। तदेव हि कञ्चित् प्रत्युच्चैर्भवति कञ्चित् नीचैः, अर्थात तदेव उच्चारण यथा अस्माभिः उक्तं यस्य स्वरः अतीव तीव्रः वर्तते तस्य कृते यत् उच्चैः प्रत्युच्चैः भवति। किन्तु कश्चन एवं भूतः यः तस्य स्वरः अति तत्र निम्नः वर्तते, उच्चारणम् अतीव मन्दस्वरेण उच्चैः स्वरेण तदापि तस्य उच्चारणं मन्दं जायते। तस्य कृते
उच्चरित सामर्थ्य युक्तस्य यद उच्चारण तत्र नीचै भवति तस्य कृते तत् उच्चैः स्यात् फलतः अत्र अनवस्थितं वर्तते। अतः भाष्यकारः कथयति तदेव हि कञ्चित् प्रत्युच्चैर्भवति कञ्चित् नीचैः एवं कश्चित् कञ्चित् अधीयमानम् आह किम् उच्चैरोरूयसे शनैः वर्तताम्। यहाँ तत्र नीचैः वदति कश्चित् अधीयमानम् आह यः अध्ययनं करोति किम् उच्चैरोरूयसे अर्थात् कथम् उच्च स्वरेण उच्चारणं विदधासि तत्र शनैः तत्र उच्चारणं करोतु भवान् एव रूपेण तमेव तथा अधीयानम् अपरम् आह किमंतर दंतकेन अधीशे उच्चैः वर्तताम्। अर्थात यह उच्चैः स्वरेण पठति तस्य स्वयमेव उच्चारण सामर्थ्यम् अधिकं वर्तते। यद्यपि सः स्वदृष्ट्या मंदेन पठति तथापि तत्र उच्चारणम् अधिकं जायते। तस्य कृते तत्र गुरुः या कश्चन अन्यः वा कथयति यत् किमुच्चैरोरूयसे इति शनैः वर्तताम्। किन्तु कश्चन एवं भूतः यः उच्चैः पठति किन्तु तस्य स्वरः अतीव मन्दः तत्र प्रकृत्या वर्तते इति कृत्वा तस्य कृते कथयति किमन्तर्दन्तकेर अधीशे अर्थात दंत मध्ये उच्चारण विधत् तत्र किंचित उच्चैः वर्ताम्। अर्थात उच्चारणं तदेव वरं भवति यत् श्रोता सम्यक्तया श्रोतुम् अर्हति अनन्तरम् उच्चारणमेव व्यर्थं वर्तते। तर्हि एवं उच्च नीचम अनवस्थित पदार्थकम तस्य अनवस्थितत्वात् संज्ञायाः अप्रसिद्धिः। अर्थात कथमपि उदात्त संज्ञायाः अनुदात्त संज्ञायाः सम्यक्तया ज्ञानम् अनया रीत्या न कर्तुं शक्यते एवं विचारः। भाष्यकारः कथयति एवं नहीं एतस्य सम्यक् विचारः करोमि। कः विचारः भवेत् नाम एवं तर्हि लक्षणं करिष्यते आयामः दारुण्यम् अणुता स्वरस्य इति उच्चैः कराणि शब्दस्य। अर्थात यस्य वर्णस्य उच्चारणे आयामः भवति दारुण्यम् अणुता स्वरस्य भवति तत् उच्चैः कराणि शब्दस्य। अर्थात यस्य वयं यदा उच्चारणं कुर्मः तदा तस्मिन् समये तस्य आयामः नाम दैर्घ्यं तत्र दीर्घता भवेत् किञ्चित्। दारुण्यम् अर्थात तत्र कठोरता भवेत्। अणुता सूक्ष्मता स्वरस्य यदा भवति तदा उच्चैः कराणि तत्र यदा एते भवन्ति तदा शब्दस्य उदात्तता भवति। भाष्यकारः स्वयमेव एतस्य व्याख्यानं ददाति। आयामः गात्राणां निग्रहः दारुण्यं स्वरस्य दारुणता रुक्षता इत्यर्थः। अणुता अर्थात स्वरस्य कंठस्य संवृतता स्वस्य कंठस्य संवृतता कंठस्य संवृतता भवेत् सामान्य रूपेण स्थितिः भवेत् तदा शब्दस्य उच्चैः उच्चारणं भवति। उच्चैः कराणि शब्दस्य अर्थात एतानि कारणानि शब्दस्य उच्चैः कराणि भवन्ति। यदा एवं स्थितिः भवति तदा सः स्वरः उदात्तः इति वक्तुं शक्यते। अन्नवसर्गः मार्दवम् उरुता स्वस्येति नीचैः कराणि। अन्नवसर्गः मार्दवम् उरुता स्वस्य इति एवं रूपेण एतानि कारणानि यदा भवन्ति तदा नीचैः कराणि शब्दस्य तस्य शब्दस्य तत्र उच्चारणे अनुदात्तता भवति। अन्नवसर्गः नाम किम् गात्राणां शिथिलता अर्थात गात्राणाम् अवयवानां तत्र गात्राणां नाम तत्र उच्चारण
संबद्ध शरीरावयवानां कंठताल्वादीनां अन्नोसर्ग अर्थात शिथिलता भवेत्, तत्र रुक्षता न भवेत्। मार्दवम स्वरस्य, स्वरस्य मार्दवम नाम मृदुता, कोमलता, स्निग्धता भवेत्। तो उरता स्वस्य बृहत्ता कंठस्य, तो नीचैकरणे सदैव रूपेण उच्चारणे कंठस्य तत्र अनुदात्तता भवति एवं उच्चारणे स्कृते। अत्र भाष्यकारः कथयति एतदपि अनैकान्तिकम्, अर्थात एवं भूतम् उच्चारणं यदा भवति तदा उदात्तता अनुदात्तता वा इति वक्तुं न शक्यते। कथं? यतो हि यद्धि अल्पप्राण सर्वोच्चैः तद्धि महाप्राण सर्वनीचैः, अर्थात एवं भूतैः कारणैः यदा वर्णस्य उच्चारणं भवति तदापि अल्पप्राणस्य सर्वोच्चैः यद्भवति तद्धि महाप्राणस्य सर्वनीचैः भवति। अर्थात यस्य सामर्थ्यम् उच्चस्वरस्य वर्तते स यदा तत्र अनुदात्तस्य उच्चारणं करोति तदा यह अल्पप्राणः वर्तते, यह महाप्राणः वर्तते, तस्य कृते तत्र सर्वनीचत्वं तस्य स्वरस्य भवति। एवं रीत्या तत्र उदात्तस्य अनुदात्तस्य वा चयनं निर्धारणं वा न कर्तुं शक्यते। तर्हि किं करणीयम्? भाष्यकारः अत्र सम्यक् समाधानं विदधाति। सिद्धं तु समान प्रक्रमवचनात्, सिद्धमेतत् कथं समाने प्रक्रमः इति वक्तव्यम्। प्रश्नः भवति कः पुनः प्रक्रमः? प्रक्रमः कः? भाष्यकारः तत्र संक्षेपेण उच्यते पुरः कंठः शिरः इति। किं तात्पर्यम् एतस्य? एतस्मिन् विषये वयं प्रदीपग्रन्थं पश्यामः। किं प्रतिपादितं प्रदीपग्रन्थे? अत्र प्रक्रमः इत्यत्र अधिकरणे घय प्रत्ययः, प्रक्रम्यन्ते वर्णाः अस्मिन् इति प्रक्रमः। तत्र यतो हि भाष्यकारः कथयति उरः प्रक्रमः, कंठः प्रक्रमः, शिरः प्रक्रमः, उरः कंठः शिरः इति एवं रूपेण उच्यते। एतस्य प्रक्रमः इत्यस्य कंठताल्वादिस्थानं प्रक्रम्यन्ते उच्चार्यन्ते वर्णाः अस्मिन् इति प्रक्रमः अर्थात् कंठताल्वादिस्थानं। तेन अयम् अर्थः एकस्मिन् ताल्वादिके स्थाने ऊर्ध्वाधः भागयुक्ते ऊर्ध्वभागेन उच्चार्यमाणः उदात्तः। एवं भूतं स्थानं यत् वर्तते उच्चारणे ताल्वादिकस्थानं यत्र ऊर्ध्वभागः वर्तते अधः भागः वर्तते। तो ऊर्ध्वभागेन उच्चार्यमाणः उदात्तः, अधरभागेन उच्चार्यमाणः अनुदात्तः। एवं उच्चैः इत्येन ऊर्ध्वभागे गृह्यते, नीचैः इत्येन अधरभागः गृह्यते। अस्य ज्ञानं कथं स्यात्? यत् अयं ताल्वादिस्थानस्य ऊर्ध्वभागः, अयं ताल्वादिस्थानस्य अधोभागः। एतस्मिन् विषये कैयटः कथयति अभ्याससमधिगम्यश्चायं स्वरविशेषः। अभ्यासेन एतस्य ज्ञानं कर्तुं न शक्यते। केवलमेव न, यः कश्चन एकवारं श्रुतवान् तर्हि तस्य उच्चारणविषये सामर्थ्यं सञ्जातं यत् अयम् उदात्तः अनुदात्तः एवं रूपेण एवं नास्ति। तस्य उच्चारणविषये तत्र अभ्यासः करणीयः। स्वतः एव तादृश अभ्यासः न भवितुमर्हति। यः कश्चन एवं भूतम् उच्चारणं विधातुं समर्थः तस्य गुरोः
समीपे स्थित्वा एव तादृश अभ्यासः करणीयः। तत्र एतस्मिन् विषये भाष्यकार कैयटः तत्र उदाहरणं प्रस्तौति। षड्जादिवद् विज्ञेय। षड्जादिवद् विज्ञेय इत्यस्य किं तात्पर्यम्? अर्थात् एतेषां स्वराणां परिज्ञानाय तत्र षड्ज ऋषभ गान्धार मध्यम पंचम धैवत निषाद इति स्वराणाम् अभ्यासेन यथा ज्ञानं वयं कर्तुं शक्नुमः तद्रीत्या एतेषाम् उच्चारणं कुर्यात्, ज्ञानं कुर्यात्। अतएव उदात्तौ निषादगन्धारौ अनुदात्तौ ऋषभधैवतौ शेषास्तु स्वरिता गेयाः षड्ज मध्यम पंचमाः एवं रूपेण तत्र पाणिनिशिक्षायाम् अन्यासु शिक्षासु च एतादृशं प्रतिपादनं तत्र जायते। एतस्मिन् विषये अन्येषां प्रातिशाख्यग्रन्थानां तत्र कः विचारः वर्तते एतस्मिन् विषये श्वः वयं सम्यक्तया एतस्य प्रतिपादनं तत्र कर्ता स्मः। अधुना अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।